अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभागनामकनरेन्द्र सुतोऽम्बरीशः सप्तानवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरात् वृथा प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रम् भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती विधन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतस्य सनिपेण परातिशीलक मन्दं जगामयमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिकेधात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् कृतोद्धृतजडो विततानकृत्याम् कृत्याम् च तामसि धराम् भुवनन्तगन्तीम् अग्रेऽभिवीक्ष्य नृपतेन पदा च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन्मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् खः कालचक्रमतिलङ्घयतीत्यपास्तक शर्वैययौ स च भवन्तमवन्तदैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषेणनुभक्ततासक ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीश पदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरधादखिलाशि रोषोष्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं ततोऽभूत् सायुज्यमाप च समां पवने शपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजातनाभागनामकनरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षन् दधौ मधुवने यमुनोपकण्ठे
पत्न्या समं सुमनसा महते वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तो वृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततानकृत्याम् कृत्याञ्च तामसि धरां भुवनान् दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वै ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यं याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्र मसावनौषीत् चक्रे गते मुनिरददखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते ओम श्री गुरुभ्यो नमः। हरि ओम। अथ श्रीमन्नारायणीयं त्रयोत्रिंशत्तमं दशकम् अम्बरीषोपाख्यानं वैवस्यताख्यमनुपुत्र नभागजाता नाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादपृथः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्शनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे
पत्न्या समं सुमनसा महति वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्र तपारणदिने भवदर्शनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तौ वृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिकेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत दृशा विजानन् क्षिप्यन् क्रुधो धृतडटो मिततान कृत्यां च तामसि धरां भुवनन्दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदांश कंपे त्वद्भक्तभादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलञ्चलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियासपश्चन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कक्कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिं नमन्तम् प्रोचे भवानहमृपेण नुभक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यम् यायाम्भरीश पदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेश पायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयात्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानं वैवस्यताख्यमनुपुत्र नभागजाता नाभागनामकसुरेन्द्र नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव तत्प्रीते सकलमेव वितन्मतोऽस्य भक्त्यैव देव न चिराद्वृथा प्रसादम् येनास्य याचमृते येनाच यास्य न मृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारं सद्वादशी व्रतमतो भवदर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्या समं सुमनसा महति वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्थपारणदिने भवदर्चनान्ते दूर्वाससास्य मुनिना भवनं प्रपेद्ये भोक्तौ वृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञातपारणमुहूर्तसमाप्तिकेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदत दिव्यदृशाभिजानन् क्षिप्यन् क्रुधोद्धृत जटो विततान कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रे विवीक्ष नृपतिर्न पदा च कंपे तद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं चलभयन् मुनिमन्वधावित्
धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैर्वै स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन् नमन्तं प्रोच्चे भवानहमृषे ननु भक्तदासः स्नानन्तपश्च विनयान्वितमेव मान्यं याहम्बरीशपदमेव भजयति भूमन् तावत् समेत्य मुनिना स्वगृहीतपादः राजापसुत्र भवदस्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च संशन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधु समृषिवृसृजन् प्रसन्नं भुक्त्वा शयन् त्वयि ततोऽपि दृढं रथोऽभूत् स्वायुज्यमाप च समां पवनेश पायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्याननाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिल गुरु भगवन्नमस्ते नारायणाखिल गुरु भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्र सुतोऽम्बरीशः सप्तार्णवावृतमही दयितोऽपि त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेभ्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं वृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान् कृत्यां च तामसि धरां भुवनन्दन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्मधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कत्कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैर्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपाद राजापसृत्य भवदस्त्रमसावनौषीत्
चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य समामनाश्वान् सम्भोज्य साधुतमृषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजातनाभागनामकसुरे नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारप्रसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीर्वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् पारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततानकृत्याम् कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदा च कंपे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन्मुनिमन्वधावीत् धावन्न शेषभुवनेषु धिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषेणनु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् ह्याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषिः विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये
अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन् नमस्ते नारायणाखिलगुरो भगवन् नमस्ते अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्र सुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे तत्सङ्गिषु त्वयि च मग्न मनस्तदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृतः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशे व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महति वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तो वृतस्य सनृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञातपारण मुहूर्त समाप्ति खेदात् पारैव पारणमकारि भवत्परेण प्राप्तौ मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो धृतचटो विततान कृत्यां च तामसि धरां भुवनन्दहन्ति अग्रे विवीक्ष नृपतिर्न पदा च कम्पे त्वद्भक्तबाधमभिवीक्ष सुदर्शनन्ते कृत्यानलं चलभयन् मुनिमन्दधावीत् धावन्नशेष भुवनेषु धियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः सर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् रोचे भवान् हमृषे ननु भक्तदासः ज्ञानन्तपस्य विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजा प्रसृत्य भवदश्रमसावनौषीत् चक्रे गते मुनिरदारखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेक समामनाश्वान् सम्भोज्य साधुतमृषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं प्रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।
अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजात नाभाग नामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् भूजान् त्विचेषु विसृजन् पशुषष्टिकोटिं तत्रार्थपारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञार्थपारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदर्थ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्याञ्च नाम सिद्धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदा च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेषभुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चं कः कालचक्रमतिलङ्घयतीत्यपास्तः सर्वैययौ च स भवन्तमवन्ततैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतो भू सायुज्यमापस च मां पवनेश पायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य
भक्त्यैव देव न चिरातभृता प्रसादम् येनास्य याचनमृतेभ्यभिरक्षणार्थम् चक्रम् भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवतश्च नात्तम् वස්සन् ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रातपारणजिने भवतच्छनान्ते दुर्वाससास्य मुनिना भवनं प्रवेते भोक्तौ व्रतश्च सनृपेण पराप्तिशीलः मन्थन् जगाम यमुनान् नियमान् विधास्यन् राज्ञातपारणमुहूर्ते समाप्तिकेथ राज्ञातपारणमुहूर्तसमाप्तिकेथ वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तथ दिव्यदृशा विजानन् क्षिप्यन् कृतोद्धृतझटो विततान कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽपि वीक्ष्य नृपतिर्न पताच्छकम्बे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वदावीत् तावन्नशेष भुवनेषु वियास पश्यन् विश्वत्रशक्रमपि ते गतवान् विरिञ्चम् चक्रमतिलङ्घयतीत्यपास्तः सर्वै ययौ स च भवन्तमवन्तदैव भूयो भवन्निलयमेत्य मुनिन् नमन्तम् प्रोचे भवानः मृषेणनुभक्तदासः जानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवतस्त्रमसावनौषीत् चक्रे घटे मुनिरधातखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनात्वान् सम्भोज्य सातु तमृषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमापच समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजातनाभाग नामक नरेन्द्रसुतोऽम्बरीषः सप्तानवावृतमही दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्थ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तौ वृतश्च स नृपेण परातिशीलः मन्दं जगाम यमुना
भोक्तुं वृतश्च स नृपेण परातिशीलः मन्दं जगामयमुना नियमान् विधास्यन् राज्ञातपारणमुहूर्तसमाप्तिकेदात् वारैव पारणमकारि भवत्परेण प्रोक्तो ददथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधो जटो विततान कृत्याञ्च तामसिधरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदा च कम्पे त्वद्भक्तवाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्कयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानामृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतं पादः राजापश्रित्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषेस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधुतमृषु विसृजन् स प्रसन्नं भुक्त्या स्वयं त्वयि ततोऽपि दृढन् स्रतोऽभूत् सायुज्यमाप च समां भवनेश पायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानं वैवस्वताख्यमनुपुत्र भागजातनाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं पश्यन् दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतिं वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्थपारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तृवृतश्च च नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञातपारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्य दृशा विजानन् क्षिप्यन् कृतो धृतजटो विततान कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु वियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम्
कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययो स च भवन्त मवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदाद किलाक्षिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेक समामनाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढन् रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। ओम नमो भगवते वासुदेवाय। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानं वैवस्वताख्यमनुपुत्र नभागजाता नाभागनामक नरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे तत्सङ्गिषु त्वयि च मग्नमनाः सदैव तत्प्रीतये सकलमेव वितन्वतोऽस्य भक्तैव देव न चिराद्धभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रन् भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं समनसा महतीं वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्रार्त्रपारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुं मृतश्च नृपेण परार्तिशीलः मन्दं जगान यमुनां नियमान् विधास्यम् राज्ञातपारणमुहूर्तसमास्तिके धात् वारैव पारणमकार्य भवत्परेण प्राप्तोऽस्तु मुनिस्तदत्त दिव्यदृशा निजानन् क्षिप्यन् क्रुधोद्धृतजटो वितता न कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्नपादकम्पे तद्भक्तबादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् दावन्नशेष भुवनेषु भिया स पश्यन् विश्वस्त्रचक्रमपि ते गतवान् विरिञ्चम् कक्कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययो स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिं नमन्तम् प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यन् याहम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेक समामनाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते।
अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानं वैवस्वताक्षमनुपुत्रनभागजातनाभागनामक नरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादवृथा प्रसादम् येनाच्च याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्शनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिं पारणदिने भक्तजनान्ते दुर्वासपास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परातिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् कृतोद्धृतजटो कृत्यां च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष नृपतिर्न पदाच्च कम्पे त्वद्भक्तपाथमभिवीक्ष सुदर्शनन्ते कृत्यानलं शलभयन्मुनिमन् सपश्यन् विश्वत्र गतवान् विरिचं कः कालचैत्यपास्तः शर्वय्ययौ स च भवन्तमिव भूयो भवन्निलयमेत्य मुनिर्नमन्तं प्रोचे भवदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यं तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसामुचिचक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागति कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधु तं ऋषि विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमापच समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताक्षमनुपुत्र नभागजात नाभागनामक नरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतमहि दयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव स्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्तैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिं तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्त समाप्तिखेदात्
वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्य दृशा विजानन् क्षिप्यन् क्रुधो धृतजटो विततान कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्न शेष भुवनेषु भिया सपश्यन् विस्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्र मसावनौषीत् चक्रे गते मुनिरदा दखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतोऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेकसमा मनाश्वान् सम्भोज्य साधुतं ऋषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदाद्वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्न शेषभुवनेषु भिया सपश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानहं ऋषे ननु भक्तदासः
ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि स्कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधुतं ऋषौ विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते इति श्रीमन्नारायणीये त्रयस्त्रिंशत्तं दशकम् अम्बरीषोपाख्यानम् वैवस्वताच्य मनुपुत्र नभागजात नावागनामकननेत्रसुतो परीक्षः सप्तार्णवामृतमहीदहितो विरेमे त्वत्सङ्गिषोद्वय च मग्नमनास्य दैव त्वत्प्रीतये सकलमेव विदन्वतोऽस्य भक्त्यैव देवनचिरात् प्रसादम् येनास्य याचनकृते व्यभिरक्षणातम् चक्रम् भवान् प्रविदधः सहस्रधारम् सत्पादशीघ्रतमतो भवदर्शनार्थम् वर्षन्ततो मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीर्विदन्वन् पूजान् विजिषु विसृजन् पशुषट्टिकोटिम् तत्रातपारणदिने भवदर्चनान्ते दुर्वाससास्यं विना भवनं प्रपेते भोक्तो वृदश्च नृपणीर्भरार्तशीलः मन्दं जगाम्यग्नान् नियमान् विधास्यन् प्राज्ञातवारणमुहूर्तसमाप्तिके तद्वारैर्वारणमकारि भवत्परेण प्राप्तो मुनिस्तततं दिव्यदृशा विजानन् क्षिप्यं कृतोत्तदृजडो विददान कृत्यान् च दामसि तरां भुवनल् तहन्तीम् अग्रे विवीक्षय नृपतीर्न पदार्चकम्पे तत्भक्तमाद्रं विवीक्षय सुदर्शनान्ते कृत्यानलं चलमयं मुनिमन्वदाभि तावन्न शेषभुवनेषु वियास पश्यन् विश्वत्र चक्रमपि ते गगवान् विरिञ्चन् तत्कालचक्रमधिलङ्कयति इत्यभासः सर्वैययौ स च मवन्तदैव भूयो भवन्निलयमेत्य मुनिर्नमन्तम् प्रोचे भवनम् अमृच्छेदनु भक्तदासः ज्ञानन्तपश्च विनयान्विदमेव मान्यम् ध्यायम् परेक्ष्य पदमेव भजेति भूमन् तावत् समेद्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्र असावनौषीत् चक्रे गदे मुनिरदादखिल शिक्षोऽस्य मयि त्वद्भक्तिमाकसि कृतेऽपि कृपाञ्च संसन्
राजा प्रदीक्षमुनिमेकसमामनाश्वान् सम्पूज्य साधुसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततो विदृढ रतोऽभूत् सायुज्यमापच समां भवनेशवाय इति श्रीमन्नारायणीये अम्बरीक्षोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम्। नारायणो अखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानं वैवस्वताख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृतः प्रसादं येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततार सहस्रधारं सद्वादशी व्रतमथो भवदर्चनार्थं वर्षन्तधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महति वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिं तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च च रूपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नुपतिर्न पदाच्च कम्पे त्वद्भक्तवाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्न शेषभुवनेषु बियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोचे भवानहमृषे ननुभक्तदासः ज्ञानं तपश्च विनयान्वितमेव मान्यं याहम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेक समामनाश्वान् सम्भोज्य साधु तमृषिं विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं त्रयस्त्रिंशतमं दशकम् अम्बरीषोपाख्यानं
वैवस्वताख्यमनुपुत्र नवागजात नाभागनामक नरेन्द्र सुतों परीश सप्तानवावृतमहीदयितो बिरेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरात् भृथा प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रवितदार सहस्रधारम् सद्वादशी वृतमथो भवदर्चनार्थं वर्षं दथौ मधुवने यपुनोपकण्ठे पत्न्या समं सुमनसा मगतिं वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोष्ठीं तत्रातपारणदिने भवदर्शनाते दुर्वाससास्य मुनिना भवनं प्रभेदे बोधुवृतक्षसनृपण परार्तिशीलः मन्दं जगामयमुनामुदिमनियमान् विदास्यन् राज्ञात् पारणमुहूर्त समाप्ति मुक्तात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्दत्त दिव्यदृशा विजानन् क्षिप्यन् क्रुधोऽथ धृतजटो विततान कृत्यां च तामसि दिदरां भुवनं तदहन्तीम् अग्रेऽभिविक्षय नृपतिर्न पदाश्च कम्पे त्वद्भक्तपादमभिवीक्ष सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्न शेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमधिलङ्घ्यतीत्यवास्तः शर्वय्ययो स च भवन्तमवन्तद्मवन्तथैव भूयो भवन्निलयमेत्य मुनिन्नमन्तं प्रोजे भवानहमृषो ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यं याह्यम्बरीषपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपस्तहदः राजापसृत्य भवतस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रदीक्षय मुनिमेकसमामनाश्वान् सम्भोज्य साधु तं ऋषि विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि तदोऽपि दृढं रतो सायुज्यमापस च मां भवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानन्नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानं वैवस्वताख्यमनुपुत्र नाभागजातनाभागनाममक नरेन्द्र सुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनः सदैव
त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादवृथाः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षिणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् सत्त्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च स नृपेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्तसमाप्तिखेदात् वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो कृत्यां च तामसिद्धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदा च कंपे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घ यतीत्यपास्तः शर्वैययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिर्नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदाधखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीषोपाख्यानम् वैवस्वताख्यमनुपुत्र नभागजाता नाभागनामक नरेन्द्रसुतोऽम्बरीशः सप्तार्णवावृतमहीदैतोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृता प्रसादम् येनास्य मृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततारसहस्रधारम् स्वाद्वादशी व्रतमतो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे
पत्न्या समं सुमनसा महती वितन्वन् पूजाञ्जुजेषु विसृजन् पशुषष्टिकोटिम् तत्रातपारनदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च सर्पेण परार्तिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राजातपारनमुहूर्तसमाप्तिकेदात् वारैव पारणमखारि भवत्परेण प्राप्तो मुनिस्ततथ दिव्यदृशा विजानन् क्षिप्यन् कृतो धृतजटो विततान कृत्यां च तामसिधरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य निपतिर्न पदाञ्च कम्पे त्वद्भक्तभादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन्मुनिवन्वधावीत् धावन्न शेषभुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कक्कालचक्रमतिलङ्घयतीत्यपास्तः सर्वैययौ स च भवन्तमवन्ततैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवान्नः मृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमे भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजा प्रसिद्ध्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरथादखिलाशिषोऽस्मै त्वद्भक्तिमाङ्गसि कृतेऽपि कृपां च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नम् भक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समापवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्यताख्यमनुपुत्र नभागजातनाभागनामक नरेन्द्र सुतोऽम्बरीशः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव ते देव न चिरादमृताः प्रसादम् येनास्य मृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् सद्वादशी व्रतमतो भवदर्शनार्थं वर्षं दधो मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महति वितन्वन् पूजाद्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारनदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं
प्रपेदे भोक्तो वृतस्य सर्पेण परार्तिशीलः मन्दं जगामयमुना नियमान् विधास्यन् प्राज्ञाथ पारणमुहूर्त समाप्ति केधाद्वारैव पारणमकारि भवत्परेण प्राप्तो मुनिस्तदथ दिव्यतृषा दृशा विजानन् क्षिप्तं कृतोद्धृतझटो विततान कृत्याञ्च तामसि धरां भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तपादमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं चलभयं मुनिमन्वधावीत् धावन्नशेषभुवनेषु भिया स पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् लङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन् नमन्तं प्रोचे भवानहमृषे ननु भक्तदासः ज्ञानं तपस्स विनयान्वितमेव मान्यं याख्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना स गृहीतपादः राजापसृज्य भवदस्त्रमवास राजापसृध्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदात चक्रे गदे मुनिरदातखिलाशिषोऽस्मै त्वद्भक्तमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रदीक्ष्णमुनिमेकसमाम नाश्वान् सम्भोज्य साधु तं ऋषि विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं रतोऽभूत् सायुज्यमाप च समाभवनेश पायाः इति श्रीमन्नारायणीये अम्बरीषोपाख्याननाम 33तमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयं 33तमं दशकम् अम्बरीषोपाख्यानम्। वैवस्वताख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्रसुतोऽम्बरीषः सप्तार्णवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृतः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थम् चक्रं भवान् प्रविततार सहस्रधारम् सद्वादशी व्रतमथो भवदर्चनार्थम् वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजान् द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारणदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च सनृपेण परार्तिशीलः मन्दं जगाम यमुनान् नियमान् विधास्यन् राज्ञाथ पारणमुहूर्त समाप्ति खेदात् वारैव पारणमकारि
भवत्परेण प्राप्तो मुनिस्तदथ दिव्यदृशा विजानन् क्षिप्यन् क्रुधोद्धृतजटो विततान कृत्याञ्च तामसि धराम् भुवनं दहन्तीम् अग्रेऽभिवीक्ष्य नृपतिर्न पदाच्च कम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनं ते कृत्यानलं शलभयन् मुनिमन्वधावीत् तावन्न शेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् प्रोचे भवानघमृषे ननु भक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदस्त्रमसावनौषीत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष्य मुनिमेकसमामनाश्वान् सम्भोज्य साधु तमृषु विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततोऽपि दृढं व्रतोऽभूत् सायुज्यमाप च समां पवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानन्नाम त्रयस्त्रिंशत्तमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् त्रयस्त्रिंशत्तमं दशकम् अम्बरीशोपाख्यानम् वैवस्वताख्यमनुपुत्रनभागजातनाभागनामक नरेन्द्रसुतोऽम्बरीशः सप्तानवावृतमहीदयितोऽपि रेमे त्वत्सङ्गिषु त्वयि च मग्नमनाः सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्त्यैव देव न चिरादभृताः प्रसादम् येनास्य याचनमृतेऽप्यभिरक्षणार्थं चक्रं भवान् प्रविततारसहस्रधारम् तद्वादशी व्रतमथो भवदर्चनार्थं वर्षं दधौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महती वितन्वन् पूजां द्विजेषु विसृजन् पशुषष्टिकोटिम् तत्राथ पारनदिने भवदर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रपेदे भोक्तुवृतश्च संनृपेण परातिशीलः मन्दं जगाम यमुना नियमान् विधास्यन् राज्ञाथ पारणमुहूर्त समाप्ति खेदात् वारैव पारणमकारि भवत् परेण प्राप्तो मुने तदथ दिव्यदृशा विजान शित्यन् क्रुधोद्धृत जटो विततान कृत्यां च तामसि धरां भुवनं दहन्तीं
अग्रेभिवीक्ष्य नृपतरुणपदासकम्पे त्वद्भक्तबाधमभिवीक्ष्य सुदर्शनन्ते कृत्यानलं शलभयन्मुनिमन्वधावीत् धावन्नशेष भुवनेषु भियास पश्यन् विश्वत्र चक्रमपि ते गतवान् विरिञ्चम् कः कालचक्रमतिलङ्घयतीत्यपास्तः शर्वय्ययौ स च भवन्तमवन्दतैव भूयो भवन्निलयमेत्य मुनिन्नमन्तम् रोचे भवानहमृषेणनुभक्तदासः ज्ञानन्तपश्च विनयान्वितमेव मान्यम् याख्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतपादः राजापसृत्य भवदक्रमसावनौषेत् चक्रे गते मुनिरदादखिलाशिषोऽस्मै त्वद्भक्तिमागसिकृतेऽपि कृपाञ्च शंसन् राजा प्रतीक्ष मुनिमेकसमामनाश्वान् सम्भोज्य साधु समृषे विसृजन् प्रसन्नं भुक्त्वा स्वयं त्वयि ततोऽपि दृढं ततोऽभूत् सायुज्यमाप च समापवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं। नारायणाखिल गुरो भगवन्नमस्ते, नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीयम् अम्बरीशोपाख्यानं त्रयस्त्रिंशत्तमं दशकं वैवस्वताख्यमनुपुत्र नभागजात नाभागनामक नरेन्द्र सुतोऽम्बरीषग सप्तानवावृतमहीतयितोऽपि रेमे त्वस्सङ्गिषु त्वयि च मग्नमना सदैव त्वत्प्रीतये सकलमेव वितन्वतोऽस्य भक्तैव देवनतिरादभृता प्रसादं येनास्य याचनमृदेव्यपिरक्षणार्थं चक्रं भवान् प्रविदधार सहस्रधारं तत्त्वादशी व्रतमतो भवतर्चनार्थं वर्षं ददौ मधुवने यमुनोपकण्ठे पत्न्या समं सुमनसा महतीं वितन्वन् पूजां त्विषेषु विसृजन् पशुषष्टिकोटिं तत्रातपारनदिने भवतर्चनान्ते दुर्वाससास्य मुनिना भवनं प्रभेदे भोक्तुवृदस्य स नृपेण परातिशीलः मन्दं जगाम यमुनां यमान् विधास्यन् राज्ञात्तपारणमुहूर्त समाप्तिखेदात् वारैव पारणमखारि भवत्परेण प्राप्तो मुनिस्तदत दिव्यदृशा विजानन् क्षिप्यन् कृदचटो विततान कृत्यां कृत्याञ्जतामसिधरां भुवनं दहन्तीम् अग्रे विवीक्ष नृपति न बदाच्च कम्पे भक्तबाधमभिवीक्ष सुदर्शनन्ते कृत्यानलं शलभयन् मुनिमन्वधावीत् धावन्नशेष भुवनेषु बियास पश्यन् विश्वत्र चक्रमभिते गतवान् विरिञ्चं कक्कालचक्रमधिलङ्घयदित्यपास्तः सर्वय्ययौ स च भवन्तमवन्दतैव भूभूयो भवन्निलयमित्य मुनितमन्तं प्रोचे भवानहंश्रेणनुभक्तदासः ज्ञानन्तभश्च विनयान्वितमेव मान्यं याह्यम्बरीशपदमेव भजेति भूमन् तावत् समेत्य मुनिना सगृहीतबाधः राजापसृत्य भवदस्त्रमसावनौषीत्
चक्रे गते मुनिरदात किलाशिषोऽस्मै त्वद्भक्तिमागसि कृतेऽपि कृपां सचंशन् राजा प्रतीक्ष मुनिमेघ समामनाश्वान् सम्भोज्य साधु तं ऋषिं विसृजन् प्रसन्नम् भुक्त्वा स्वयं त्वयि ततो विदृढं रथोऽभूत् भुक्त्वा स्वयं त्वयि ततो विदृढं रथोऽभूत् सायुज्यमाप च समां भवनेशपायाः इति श्रीमन्नारायणीये अम्बरीशोपाख्यानं नाम त्रयस्त्रिंशत्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते।